श्रीगुरुभ्यो नमः। हरिः ओं श्रीगणेशाय नमः। श्रीमात्रे नमः। श्रीमद्देवी भागवत महापुराण मूलपारायणं तदङ्गं श्रीमद्देवी भागवत महापुराण माहात्म्यम् अध्यायम् 5। ओं नमः चण्डिकायै ऋषयौ ऊचुः सूत महाभाग श्रुतं माहात्म्यमुत्तमम् अधुना श्रोतुमिच्छामः पुराणश्रवणे विधिं। सूत उवाच श्रूयता मुनयः सर्वे पुराणश्रवणे विधिं नराणां शृण्वतां येन सिद्धिः स्यात् सार्वकामिकीः। आदौ दैवज्ञमाहूय मुहूर्तं कल्पयेत् सुधीः आरभ्य शुचिमासं तु मासषट्कं शुभावहं हस्त अश्विमूलपुष्यर्क्षे ब्रह्ममैत्रेन्दुवैष्णवे सद्दितौ शुभवारे च पुराणश्रवणं शुभम्। गुरुबाद्वेदवेदाब्ज शराङ्घाद्धिगुणैक्रमात् धर्माप्तिरिन्दिर प्राप्तिः कथासिद्धिः परं सुखं पीडात् शुभति भयं ज्ञानप्राप्तिक्रमात् फलं पुराणश्रवणे चक्रं शोधयेच्छिवभाषितम् अथवा प्रीतये देव्या नवरात्रचतुष्टये शृणुयादन्यमासेऽपि तिथिर्वारक्षशोदिते संभारं तादृशं कार्यं विवाहादौ च यादृशं नवाह यज्ञे चाप्यस्मिन् विधेयं यत्नतो बुधैः सहाया बहवः कार्या तम्बोलभ विवर्जिता चतुराक्षवदान्याश्च देवी भक्तिपरा नराः प्रेष्या यत्नेन वार्तेयं देशे देशे जने जने आगन्तव्यं मिहावश्यं कथा देव्या भविष्यति सौराष्ट्रगणपत्याश्च शैवत शाक्ताश्च वैष्णवाः सर्वेषामपि सेव्येयं यतो देवा सशाक्तयः श्रीमद्देवी भागवत पीयूषर सलोलुभैः आगन्तव्यं विशेषेण कथार्थं प्रेम तत्परैः ब्राह्मणाद्याश्च ये वर्णाः स्त्रियश्चाश्रमिणस्तथा सकामाश्चाभिनिष्कामाः पातव्यं तैः नावकाशः कदाचिन्त्यास्नवाः श्रवणेऽपि तैः आगन्तव्यं यथा कालं यज्ञे पुण्याक्षणस्थितिः विनयेनैव कर्तव्यमेवमाकारणं नृणाम् आगतानां च कर्तव्यं वासस्थानं यथोचितं कथास्थानं प्रकर्तव्यं भूमौ मार्जनपूर्वकं लेपनं गोमयेनाथ विशालायां मनोरमं कार्यस्तु मण्डपो रम्यो रम्भास्तम्भो पशोपितः विधानमुपरितिष्ठात् पताकाध्वजराजितः वक्तुच्छैवासनं दिव्यं सुखास्तरणसंयुतं रचितव्यं प्रयत्नेन पराङ्मुखां वाप्युतं मुखं यथोचितानि कुर्वीत श्रोतॄणामासनानि च नूॄणां चैवात नारीणां कथाश्रवणहेतवे वाग्मीदान्तच्च शास्त्रज्ञो देव्याराधन तत्परः दयालुर्निस्पृहो दक्षो धीरो वक्तोत्तमो मतः ब्रह्मण्यो देवता भक्तः कथारसपरायणः उदारो लोलुपो नम्रः श्रोतो हिंसादिवर्जितः पाखण्डनिरतो लुप्तः स्त्रैणो धर्मध्वजस्तथा निष्ठुरक्रोधनो वक्ता देवी यज्ञेन शस्यते संशयच्छेदनायैकः पण्डितश्च तथा गुणः श्रोतृबोधकृतो व्यग्रः कार्यो वक्तुः सहायकृत् मुहूर्तदिवसाद्धर्वाक्तृश्रोत्रादिभिर्जनैः कर्तव्यं क्षौरकर्मादि ततो नियमकल्पनम् अरुणोदयवेलायां स्नायाचौषं विधाय च सन्ध्यातर्पणकार्यं च नित्यं संक्षेपतश्चरेत् कथाश्रवणयोग्यत्वसिद्धये काश्च दापयेत् समस्तविघ्नहस्तारं माधव गणपतिं यजेत् कलशां चापि संस्थाप्य पूजयेत् तत्र तिग्भवान् वडुकं क्षेत्रपालं च योगिनी मातृकास्तथा तुलसीं चापि सम्पूज्य गृहान् विष्णुं च शङ्करं नवाक्षरेण मनुना
पूजये जगदम्बिकां सर्वोपचारै सम्पूज्ये श्रीभागवतपुस्तकं श्रीदेव्या वाङ्मयीं मूर्तिं यथावच्छोभनाक्षरं कथाविघ्नोपशान्त्यर्थं वृणुयात् पञ्चवाटवान् जाप्यो नवार्णमन्त्रस्थैः पाठ्यः सप्तशतिस्तवः प्रदक्षिणनमस्कारान् कृत्वान्ते स्तुतिमाचरेत्। कात्यायनि महामाये भवानि भुवनेश्वरी संसारसागरे मग्नं मामुद्ध वक्तारञ्चापि सम्पूज्य व्यासबुद्ध्या यतात्मवान् माल्यालङ्कारवस्त्राद्यैः सम्भूष्य प्रार्थयेच्छतं सर्वशास्त्रेतिहासज्ञ व्यासरूप नमोऽस्तु ते कदा चन्द्रोदयेनान्तः स्तमस्तोमं निराकुरु तदग्रे तु नवाहान्तं कर्तव्या नियमास्तथा बिभ्रादीनुपवेश्यादौ सम्पूज्योपविशोत्स्वयं श्रोतव्यं सावधानेन चतुर्वर्गफलाप्तये ग्रहपुत्रकलप्राप्तधनचिन्तामपास्य च सूर्योदयं समारभ्य किञ्चित् सूर्येऽवशेषिते मुहूर्तमात्रं विश्रम्य मध्याह्ने वाचयेत् सुधीः मलमूत्रजया यैषां लघुभोजनमिष्यते हविष्यान्नं वरं भोज्यं सकृदेव कथार्थिना अथवा स्यात् फलाहारी भयो भुक्त्वा कृताशनः यथा स्यान्न कदा विघ्नस्तथा कार्यं विचक्षणैः। कथाश्रवणनिष्ठानां वक्ष्यामि नियमं द्विजाः ब्रह्मविष्णुमहेशानां मध्ये ये भेददर्शिनः दिवि भक्तिविहीना ये पाखण्डा हिंसका कलाः विप्रद्रुहो नास्तिका ये न ते योग्या कथाश्रवे ब्रह्मस्वहरणे लुप्ताः परधारधनेषु च देवस्वहरणे तेषां नाधिकार कथाश्रवे ब्रह्मचारी च भूषायी सत्यवक्ता जितेन्द्रियः कथा समाप्तौ भुञ्जीत पत्रावल्यां यतात्मवान् वृन्दाकञ्च कलिन्दञ्च तैलञ्च द्विदलं मधु दग्धमन्नं पर्युषितं भावदुष्टं त्यजेत् प्रति आमीषञ्च मचूरान्नम् उदक्यादृष्टमेव च रसोनं मूलकं हिङ्गुं फलाण्डं कृञ्जनं तथा कूष्माण्डं नलिकाशाकं न भुञ्जीत कथाव्रती कामं क्रोधं मदं लोभं दम्भं मानञ्च वर्जयेत् विप्रदृक्पतितव्रात्य स्वभागयवनान्त्यजैः उदक्य या वेदबाह्यैर्न वदेत्य कथाव्रती वेदो गोकुरु विप्राणां स्त्रीराज्ञां महतां तथा देवानां देवभक्तानां न निन्दां शृणुयादपि विनयं चार्जवं शौचं दयां च मितभाषणम् उदारं मानसं चैव कुर्याद्यस्तु कथाव्रती श्वित्री कुण्ठी क्षयी रुक् भाग्यहीनश्च पापकृत दरिद्रश्चानपद्यश्च भक्ते मां शृणुयात् कथां वन्द्या वा काकवन्द्या वा दुर्भगा वा मृतार्पका पदद्गर्भाङ्गनाया च धाभिश्राव्या तथा कथा धर्मार्थकाममोक्षां च यो वाञ्छति विनाश्रमं भगवत्या भागवतं श्रोतव्यं तेन यत्नतः कथाधिनानि चैतानि नवयज्ञैः समानिः तेषु दत्तं हुतं जप्तम् अनन्तफलतं भवेत् एवं व्रतं नवाहं तु कृत्वोद्यापनमाचरेत् महाष्टमी व्रतं यद्वत् तथा कार्यं फलेप्सुभिः निष्कामश्रवणेनैव भूता मुक्तिं व्रजन्ति भोगमोक्षप्रदानॄणां यतो भगवती परा पुस्तकस्य च वक्तुश्च पूजा कार्या तु नित्यशः वक्त्रा दत्तं प्रसादं तु गृहीणीयात् भक्तिपूर्वकं कुमारी पूजयेन्नित्यं भोजयेत् प्रार्थयेच्छयः सुवासिनिश्च विप्रांश्च तस्य सिद्धिर्न संशयः गायत्र्या नाम सहस्रं समाप्तवद्वा पठेत् विष्णो नाम सहस्रं च सर्वदोषोपशान्तये
यस्य स्मृत्या च नामोक्त्या तपोयज्ञक्रियादिषु न्यूनं सम्पूर्णतां याति तस्माद् विष्णुञ्च कीर्तयेत् देव्या सप्तशती मन्त्रैः समाप्तौ होममाचरेत् देवी माहात्म्यमूलेन नवार्णमनुदातवा गायत्र्या त्वदवा होमः पायसेन ससर्पिषा यतो भागवतं त्वेदत् गायत्रीमयमीरितं वाचकं दोषयेत् सम्यक् वस्त्रभूषादनादिभिः प्रसन्ने वाचके सर्वाः प्रसन्नास्तस्य देवताः ब्राह्मणान् भोजयेत् भक्त्या दक्षिणाभिश्च दोषयेत् पृथिव्यां देवरूपास्ते दुष्टैर्वीप्सितं फलं सुवासिनी कुमारी च देवी भक्त्या च भोजयेत् ताभ्योऽपि दक्षिणां दत्त्वा प्रार्थयेत् सिद्धिमात्मनः दद्याद्दानानि धान्यानि सुवर्णं कापयस्विनीः हयानिपान्मेदिनी च तस्य स्यादक्षयं फलम् देवी भागवतं चैतल्लिखितं शोभनाक्षरं हेमसिंहासने स्थाप्य पट्टवस्त्रेण वेष्टितम् अष्टम्यां वा नवम्यां च वाचकायार्चिताय च दध्यात् स भोगान् भुक्त्वेह दुर्लभं मोक्षमाप्नुयात् दरिद्रतो दुर्बलो बालः तरुणो जरठोऽपि वा पुराणवेत्ता वन्द्यः स्याद्पूज्यामान्यश्च सर्वदा सन्ति लोकस्य बहवो गुरवो गुणजन्मतः सर्वेषामपि देशां च पुराणज्ञः परो गुरुः पौराणिको ब्राह्मणस्तु व्यासासनसमाश्रितः असम्पूज्य पुराणं तु ताम्बूलकुसुमादिभिः ये शृण्वन्ति कथां देव्याः ते दरिद्रा भवन्ति कीर्त्यमानं कथां त्यक्त्वा ये व्रजन्त्यन्त्यतो नराः भोगान्तरे प्रणश्यन्ति तेषां दाराश्च सम्पदः ये च दुःखासनारूढाः कथां शृण्वन्ति दाम्बिका ते वयसा भवन्त्यत्र भुक्त्वा निरययातनां ये चाट्यासनसंस्थाश्च ये वीरासनसंस्थिताः शृण्वन्ति च कथां दिव्यां ते स्युरर्जुनसाकिनः कथायां कीर्त्यमानायां ये वदन्ति तुरुत्तरं रासपा ये शृण्वन्ति कथां वक्तुः समानासनसंस्थिताः गुरुतल्पसमं पापं लभन्ते नरकालयः ये चाप्रणम्य शृण्वन्ति ते भवन्ति विषद्रुमाः शयाना येऽपि शृण्वन्ति भवन्त्यजगराहयः ये कदाचन पौराणिं न शृण्वन्ति कथां नरः आह ते घोरं नरकं भुक्त्वा भवन्ति वनसूकराः ये कथां नानुमोदन्ते विघ्नं कुर्वन्ति ये शठाः कोट्यब्धं निरयं भुक्त्वा भवन्ति ग्रामसूकराः आसनं भाजनं द्रव्यं फलं वस्त्राणि कम्बलम् पुराणानां तु सर्वेषां श्रवणाद्यत्फलं लभेत् तस्माच्च गुणं पुण्यं देवी भागवताल्लभेत् यथा सरित्सु प्रवरा गङ्गादेवेषु शङ्करः काव्ये रामायणं यद्वज्ज्योतिष्मन्तु यथा रविः आह्लादकानां चन्द्रश्च धनानां च यथा यशः क्षमावतां यथा भूमिः गाम्भीर्ये सागरो यथा मन्त्राणां चैव सावित्री पापनाशे हरिस्मृतिः अष्टादशपुराणानां देवी भागवतं तथा येन केनाप्युपायेन नवकृत्वा शृणोति ये चेत् न शक्यं
भूतप्रेतविनाशाय राज्यलाभाय शत्रुतः पुत्रलाभाय शृणुयात् देवी भागवतं द्विजाः श्रीमद्भागवतं यस्तु पठेद्वा शृणुयादपि श्लोकार्धं श्लोकपादं वा स याति परमां गतिं भगवत्या स्वयं देव्या श्लोकार्धेन प्रकाशितं शिष्यप्रशिष्यद्वारेण तदेव विपुलीकृतं न गायत्र्या परो धर्मो न गायत्र्या परं तपः न गायत्र्या समो देवो न गायत्र्या परो मनुः घातारं त्रायते यस्मात् गायत्री तेन सोच्यते यात् सा श्रीमद्भागवतं पुराणममलं यद्ब्राह्मणानां धनं धर्मो धर्मसुतेन यत्र गतितो नारायणेनामलः गायत्र्याश्च रहस्यमत्र च मणिद्वीपश्च सवर्णितः देव्या हिमभूभृते भगवती गीता च गीता स्वयं तस्मान्नास्य पुराणस्य लोके अन्यसदृशं परम् अतः सदैव संसेव्यं देवी भागवतं द्विजाः यस्या प्रभावमखिलं न हि वेददाता नो वा हरिर्न गिरिशो न हि चाप्यनन्तः अंशांशका अपि च ते किमुतान्यदेवाः तस्यै नमोऽस्तु सततं जगदम्बिकायै यत्पादपङ्कजरजसमवाप्य विश्वं ब्रह्मा सृजयनु च बिभर्ति विष्णुः रुद्रश्च संहरति नेतरता समर्थाः तस्यै नमोऽस्तु सततं जगदम्बिकायै सुधाकूपारान्तस्त्रिदशदुर्वाटि विलसिते मणिद्वीपे चिन्तामणिमयगृहे चित्ररुचिरे विराजन्ति मम्बां परशिवहृति स्वेरवदनां नरो ध्यात्वा भोगं भजति खलु मोक्षं च लभते ब्रह्मेशाच्युतसक्रात्यैः महर्षिभिरुपासिता जगतां श्रेयसे सास्तु मणिद्वीपातिदेवता इति श्रीमत्स्कन्दपुराणे मानसखण्डे श्रीमद्देवी भागवतमाहात्म्ये श्रीदेवी भागवत श्रवण विधि वर्णनं नाम पंचमोऽध्यायः इदं श्रीमद्देवी भागवत माहात्म्यं समाप्तम्। ओम श्री जगदम्बार्पणमस्तु।